यो विष्णु विष्णुभक्तिमान् कार्तिकं सपठेत् रात्रौ शतमष्टोत्तरं क्रमान् पीताम्बरधरो ध्रीम सुगन्धे पुष्पचन्दने पुस्तकं पूजयित्वा तो नैवेद्यादिभिरेव च राधाधानकृतो धीरो वनमाला विभूषितः ततमष्टोत्तरं देवी पठेन्नाम सहस्रकम् तत्र शुक्ले च कृष्णे च कुहु शुक्लादिवासरिः। पठितव्यं प्रयत्नेन त्रैलोक्यमोक्षये क्षणः तुलसीमालया युक्तो विष्णुः भक्तितत्परः रविवारे च शुक्ले च द्वादशं स्वातवासरिः ब्राह्मणं पूजयित्वा च भोजयित्वा विधानतः पठे नाम सहस्रं च ततः प्रजायते महानिशायं सतं विष्णुभूया पठित्सदः देशान्तरागता लक्ष्मीः समायाति न संशय त्रैलोक्या च महादेवी सुन्दर्या काममोहिता मुद्राशयं समायान्ति वैष्णवं च भजन्ति तां रोगी रोगात् प्रमुच्येत बुद्धमोच्यत बन्धनात् गुर्भिः जनयेत् पुत्रं गम्यादित्यति सत्परे राजलोकं सतां यान्ति किं पुनः क्षुद्रमानवः सहस्रनाम श्रवणात् पठनात् पूजनं गृहे धारणा सर्वमाप्नोति विष्णुः नात्र संशयः। वंशीवटे चान्नवटे तथा पिप्लकेऽथवा।